श्री श्री ब्रह्मसंहिता. ईश्वर परमा कृष्ण सच्चिदानंद विग्रह अनादिरादिर गोविंद सर्व कारण कारणम चिंतामणि प्रकर सद्म सुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तं लक्ष्मी सहस्र शतसंभ्रम सेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि वेणुं कनन्दमरविन्ददलायताक्षं वरहावतं समसितं बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशे रत्नागणम्बनकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानेषु सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति आनन्दचिन्मय सदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्तास्तु कोटिशतवत्सरसम्प्रगम्य वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिन्धुविचिन्त्यतत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यस्वरचितं जगदण्डकोटि यच्चक्तिरस्ति जगदण्डचयायदण्ड अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनिजा सदैव सम्प्राप्य रूपमहिमासनयानुभूषा सुक्तेरेमेव निगमप्रतिशस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिरेव निजरूपतया कलाभि गोलोकैव निश्चित्यक्लात्मूर्तो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचरितभक्तिविलोचनेनं सन्ता सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्दगुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिशुक्लानियमेन तिष्ठं नानावतारमकरोत् भुवनेषु किन्तु कृष्णा स्वयं समुद्भव परमपमानो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभूतो जगदण्डकोटिकोटिष्वशेषवसुधादिभूतिबिन्दं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषये वेदवितायमानं सत्त्वावलम्ब्य परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मया मनसूय प्राणिनं प्रतिफलं स्वरतामपेत्य लीलायतेन मोहनानि जयत्रजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नितले च तस्यं देवी महेशहृदां सुते शुते शुते ते प्रभावनि च अभिताच्येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायव यस्य भुवनानि भर्ति दुर्गा इच्छानुरूपमपि चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधिविकारविशेषयोगा सञ्जायते न हि तथा पृथगस्तेतु यः सम्पदामपि तथा सम्पैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव दशान्तरमभ्युपेत्य दीपायते विवृते तु समानधर्मा यस्यादृके विषविष्णुतया उभाति गोविन्दमादिपुरुषं तमहं भजामि यह कारणार्णवजले भजति स्म योग निद्रामनन्दजगदण्ड सर्वमुखपा आधारशक्तिमवलम्ब्य परांशुमूर्ति गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमतावलम्ब्य जीवन्दिलं विलजा जगदण्डनाथा विष्णुर्महान् शेषकलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वानतास्मि सकलेषु निजेषु तेजं सियं कियत् प्रकटेद्यपि तद्वदत्र ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विन्दायकं मम वन्दे प्रणामसमयसगनादिराजं विघ्नान्विहन्तुमलमस्य जगत्रेशं गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महि गगनमरुस्तस्य कालस्तदात्मनसीति जगत्त्रयाणि अस्माद्भवन्ति वहन्ति विशन्त्यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चासुरेश्वविता सकलग्रहाणा राजा समस्तसुरमूर्तिर्शेषतेज यस्याग्नया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्पापञ्चयाश्रितेश्च पांशि धर्मादिकीटपतगावदेश्च जीवा यद्वत्र मातृभ्यो प्रकटप्रभा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमतवेन्द्रमहोत्सकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्धति किन्तु च भक्तिभाजा गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयादिभीतिवात्सल्यमोह गुरुगौरवस्य विभावे सञ्चिन्त्य तस्य सदृशं तनुमापुरेते गोविन्दमादिपुरुषं नमः प्रिया कान्ता कान्तपरमपुरुषः कल्पतरो ध्रुमाभूमि चिन्तामणि गणमयि तोयमृतं कथागानं नाट्यं गौनप्रिय वंशीप्रियसखि चिदानन्दं ज्योतिपरमपि सत्
स यत्र शिराब्धि स्रवति सुरभिवेच्च सुमानिमेषार्धक्यमनयत्रापि संभजे श्वेतं दीपं तमहिं गोलकमिति मिदन्तस्ते सन्ता ऋतुविरलचारा कतिपय श्री श्री ब्रह्म सहिता की जय। श्री राधा गोविंद भगवान की जय। श्री राधा पंडरीनाथ भगवान की जय। श्री राधा वृंदावन चंद्र भगवान की जय। राधा कुंज बिहारी भगवान की जय। श्री राधा गोपीनाथ भगवान की जय। श्री